श्रीदेवदेव देवेश देवतार्चनमुत्तमम्। तत्सर्वं श्रोतुमिच्छामि ब्रूहि मे पुरुषोत्तम। श्रीभगवानुवाच। गण्डक्यां चोत्तरे तीरे गिरिराजस्य दक्षिणे दशयोजनविस्तीर्णाम् महाक्षेत्रवसुन्धरा। शालिग्रामो भवेद्देवो देवी द्वारावती भवेत्। उभयोः सङ्गमो यत्र मुक्तिस्तत्र न संशयः। शालिग्रामशिला यत्र यत्र द्वारावती शिला। उभयोः सङ्गमो यत्र मुक्तिस्तत्र न संशयः।